गणेशद्वादशनामस्तोत्रम्। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। गणानामधिपश्छन्दो गजवक्त्रस्त्रिलोचनः प्रसन्नो भव मे नित्यं वरदातर्विनायका। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः। धूम्रकेतुर्गणाध्यक्षो फालचन्द्रो गजाननः द्वादशैतानि नामानि गणेशस्य तु यः पठेत् विद्यार्थी लभते विद्यां धनार्थी विपुलं धनम् इष्टकामं तु कामार्थी धर्मार्थी मोक्षमक्षयम् विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटे चैव विघ्नस्तस्य न जायते। इति मुद्गलपुराणोक्तं श्रीगणेशद्वादशनामस्तोत्रं सम्पूर्णम्। प्रथमस्तु महादेवो द्वितीयस्तु महेश्वरः तृतीयः शङ्करो ज्ञेयः चतुर्थो वृषभध्वजः पञ्चमः कृत्तिवासाश्च षष्ठः कामाङ्गनाशनः सप्तमो देवदेवेशः श्रीकण्ठश्चाष्टमः स्मृतः ईश्वरो नवमो ज्ञेयो दशमः पार्वतीपतिः रुद्र एकादशश्चैव द्वादशः शिव उच्यते। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः कृतघ्नश्चैव गोघ्नश्च ब्रह्मः गुरुतल्पगः स्त्रीबालघातुकश्चैव सुरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो रुद्रलोकं स गच्छति। इति श्रीशिवद्वादशनामस्तोत्रं सम्पूर्णम्। आञ्जनेयद्वादशनामस्तोत्रम्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुणः सकः पिङ्गाक्षोमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठेन्नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। श्रीरामद्वादशनामस्तोत्रम्। प्रथमं श्रीधरं विद्या
विद्या द्वितीयं रघुनायकं तृतीयं रामचन्द्रं च चतुर्थं रावणान्तकम् पञ्चमं लोकपूज्यं च षष्ठमं जानकीपतिं सप्तमं वासुदेवं च श्रीरामं चाष्टमं तथा नवमं जलदश्यामं दशमं लक्ष्मणाग्रजम् एकादशं च गोविन्दं द्वादशं सेतुबन्धनं द्वादशैतानि नामानि यः पठेत् श्रद्धयान्वितः अर्धरात्रे तु द्वादश्यां कुष्ठदारिद्र्यनाशनम् अरण्ये चैव सङ्ग्रामे अग्नौ भयनिवारणं ब्रह्महत्यासुरापानं गोहत्यादिनिवारणं सप्तवारं पठेन्नित्यं सर्वारिष्टनिवारणं ग्रहणे च जले स्थित्वा नदीतीरे विशेषतः अश्वमेधशतं पुण्यं ब्रह्मलोकं गमिष्यति। इति श्रीस्कान्दपुराणे उत्तरखण्डे श्री उमामहेश्वरसंवादे श्रीरामद्वादशनामस्तोत्रं सम्पूर्णम्। सरस्वती द्वादशनामस्तोत्रम्। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तमष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्य प्रसन्ना परमेश्वरी सा मे वसतु जिह्वाग्रे ब्रह्मरूपा सरस्वती। इति श्रीसरस्वती द्वादशनामस्तोत्रं सम्पूर्णम्। प्रथमं दक्षिणामूर्ति द्वितीयं मुनिसेवितः ब्रह्मरूपी तृतीयं च चतुर्थं तु गुरुत्तमः पञ्चमं वटमूलस्थः षष्ठं वेदप्रियस्तथा सप्तमं तु महायोगी ह्यष्टमं त्रिजगद्गुरुः नवमं च विशुद्धात्मा दशमं कामितार्थतः एकादशं महातेजा द्वादशं मोक्षदायकः द्वादशैतानि नामानि सर्वलोकगुरोः कलौ यः पठेन्नित्यमाप्नोति नरो विद्यामनुत्तमाम्। प्रथमं दक्षिणामूर्ति द्वितीयं मुनिसेवितः
ब्रह्मरूपी तृतीयं च चतुर्थं तु गुरुत्तमः पञ्चमं वटमूलस्थः षष्ठं वेदप्रियस्तथा सप्तमं तु महायोगी ह्यष्टमं त्रिजगद्गुरुः नवमं च विशुद्धात्मा दशमं कामितार्थतः एकादशं महातेजा द्वादशं मोक्षदायकः द्वादशैतानि नामानि सर्वलोकगुरोः कलौ यः पठेन्नित्यमाप्नोति नरो विद्यामनुत्तमाम् श्रीदेवी प्रथमं नाम द्वितीयममृतोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं लोकसुन्दरी पञ्चमं विष्णुपत्नी च षष्ठं स्यात् वैष्णवी तथा सप्तमं तु वरारोहा अष्टमं हरिवल्लभा नवमं सार्ङ्गिणी प्रोक्ता दशमं देवदेविका एकादशं तु लक्ष्मीः स्यात् द्वादशं श्रीहरिप्रिया द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः आयुरारोग्यमैश्वर्यं तस्य पुण्यफलप्रदम् श्रीवेङ्कटेश्वर द्वादशनामस्तोत्रम् अस्य श्रीवेङ्कटेशद्वादशनामस्तोत्रमहामन्त्रस्य ब्रह्मऋषिः अनुष्टुप् छन्दः श्रीवेङ्कटेश्वरो देवता इष्टार्थे विनियोगः नारायणो जगन्नाथो वारिजासनवन्दितः स्वामी पुष्करिणीवासी शङ्खचक्रगदाधरः पीताम्बरधरो देवो गरुडासनशोभितः कन्दर्पकोटिलावण्यः कमलायतलोचनः इन्दिरापतिगोविन्दः चन्द्रसूर्यप्रभाकरः विश्वात्मा विश्वलोकेशो जय श्रीवेङ्कटेश्वरः एतद्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः दारिद्र्यदुःखनिर्मुक्तो धनधान्यसमृद्धिमान् जनवश्यं राजवश्यं सर्वकामार्थसिद्धिदं दिव्यतेजः समाप्नोति दीर्घमायुश्च विन्दति ग्रहरोगादिनाशं च कामितार्थफलप्रदम् इह जन्मनि सौख्यं च विष्णुसायुज्यमाप्नुयात् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे श्रीवेङ्कटेशद्वादशनामस्तोत्रं सम्पूर्णम् आदित्यप्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः नवमं दिनकृत् प्रोक्तं दशमं द्वादशात्मकः
एकादशं त्रयीमूर्ति द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति दद्रुकुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदं यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च इति श्री आदित्यद्वादशनामस्तोत्रं सम्पूर्णम्।